ओम श्रौत्रारहन्ति जनिर्उण्णैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 17 पाठः गतपाठः प्रवृत्तः। अस्मिन् 17 पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं दधातेर्हिः इति। तकारादौ किति परतः धा धातोः स्थाने हि इति आदेशः भवति इति सूत्रस्य अस्य अर्थः दृष्टः। ततः तत्र अभिहितं निहितम् इत्यादीनि उदाहरणानि दृष्टानि। तदनन्तरं दोदद्घोः इति सूत्रं पठितं। गुसंज्ञकस्य दा इत्यस्य दत् स्यात् तादौ किति इति सूत्रस्य अर्थः दृष्टः। चर्त्वे सति दत्तः इति रूपं तत्र सिद्धं भवति। गुसंज्ञकः यदि न भवति धातुः तदा तु दातः इत्येव भवति। सूत्रे आदेशः किमन्तः इत्येतस्मिन् विषये विविधानि मतानि दृष्टानि। तान्तः वा अयम् आदेशः इति आदौ उक्तं, न चैवं विदत्तम् इत्यादौ उपसर्गस्य दस्ति इति दीर्घापत्तिः तकारादौ तद्विधानात् इति तान्तत्वेन अस्य आदेशस्य स्वीकारे अपि या कापि अनिष्टता नास्ति इति प्रतिपादितं। ततः उक्तं दान्तो वा धान्तो वा। तत्र उक्तं न च दान्तत्वे निष्ठानत्वं धान्तत्वे झषस्तथोः इति धत्तुं शङ्क्यं सन्निपातपरिभाषा विरोधात् इति पठितं। ततः अच उपसर्गात्तः इति अग्रिमं सूत्रम् अस्माभिः पठितम्। अजन्तात् उपसर्गात् परस्य दा इत्यस्य घोः अचः तः स्यात् तादौ किति चर्त्वे सति प्रत्तः अवत्तः इत्यादीनि रूपाणि भवन्ति इति अस्माभिः तत्र दृष्टम्। ततः तत्र श्लोकवार्तिकं पठितम्। अवदत्तं विदत्तं च प्रदत्तं चादिकर्मणि सुदत्तम् अनुदत्तं च निदत्तमिति चेष्यते इति इदं श्लोकवार्तिकं वयं पठितवन्तः। च शब्दात् यथा प्राप्तं नाम एतेषु तत्र दद्भावः दृश्यते। अत्र घोः अचः तत्त्वं न भवति इति पठितं। नाम दद्भावस्य तत्त्वम् अपवादभूतं खलु, तन्न भवति इति प्रयोगं लक्ष्यीकृत्येव इदम् उक्तम्। ततः दस्ति इति सूत्रं पठितम्। इगन्तोपसर्गस्य दीर्घः स्यात् दादेशः यः तकारः तदादौ उत्तरपदे इति सूत्रार्थः दृष्टः। खरिच इति चर्त्वम् आश्रयात् सिद्धं। नाम यदि खरिच इत्यनेन एतस्य असिद्धत्वेन परतः चर्त्वमेव न स्यात् दकारस्य, तर्हि तकारः एव न लभ्येत। तकारः एव न यदि लभ्येत तर्हि दस्ति इति सूत्रवैयर्थ्यं स्यात्। अतः दस्ति इत्यत्र ति इति ग्रहणसामर्थ्यात् प्रकृते असिद्धत्वं न भवति, सिद्धत्वमेव भवति चर्त्वस्य। नीतं सूक्तम् इति रूपं साधितं। ततः पूर्वं पठितस्य घुमास्थकापाजाहादिसाङ्घलित्येतस्य अपि उदाहरणानि अत्र उक्तानि। धीतं गीतं पीतं जनसनखन इत्यादिसूत्रस्य आत्वसम्बद्धस्य उदाहरणानि जातं सातं खातम् इत्यादीनि पठितानि।
ततः अदोजग्धिर्ल्यप्तिकिति इति अग्रिमं सूत्रम् अस्माभिः पठितं पठ्यमानम् अस्ति. तत्र उक्तं ल्यपिति लुप्तसप्तमीकम् अधः जग्धिः स्यात् ल्यपितादौ किति च. तत् ल्यपितादौ किति च इकारः अत्र उच्चारणार्थः अस्ति इत्युक्तं. ततः च धत्वं भवति इत्युक्तं. झषस्तथोर्धोधः इति नाम तत्र जग्धः इत्येतस्य रूपस्य साधनाय इदं सर्वम् उच्यमानम् अस्ति. अत्र अस्माभिः विषयः अयं पठ्यमानः अस्ति, पूर्णतया तु न पठितः. गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्. दीर्घे कर्तव्ये चर्त्वस्यासिद्धत्वे दादेशे तकाराद्युत्तरपदत्वाभावादित्यत आह खरि चेति चर्त्वमाश्रयात् सिद्धमिति. दादेशतकारमाश्रित्य विधीयमाने दीर्घे चर्त्वं नासिद्धं. चर्त्वसिद्धं तकारमाश्रित्य विधिफलादित्यर्थः. सूक्तमिति तु चिन्त्यं. गतिश्च इति सूत्रभाष्यवार्तिकयोः सुदत्तमित्यत्र अजोपसर्गात्तः इति तत्त्वे कर्तव्ये सोरुपसर्गत्वं नेति प्रपञ्चितत्वात्. अथ धेड्गापाधातुभ्यः क्ते आह घुमास्थेति धीतमिति. दधातेर्हि इत्यत्र श्लुविकरणग्रहणान्न हि भावः. अदो जग्धिः धत्वमिति जग्धत्त इति स्थिते झषस्तथोर्धोधः इति तकारस्य धकार इत्यर्थः इति. एतावत् पर्यन्तं तत्र व्याख्याभागं वयं पठितवन्तः. इदानीम् अयञ्च अस्माकं क्रमे सप्तविंशः पाठः पूर्वकृदन्तप्रकरणस्यास्य प्रवृत्तः अभूत्. अधुना अस्य पूर्वकृदन्तप्रकरणस्य अस्माकं क्रमे अष्टाविंशः पाठः आरब्धः भवति. तत्र अग्रे अस्माभिः अग्रिमं सूत्रं पठनीयं वर्तते. तत्र जग्ध इति रूपाय अद धातोः क्तप्रत्यये सति अदो जग्धिर्ल्यप्तिकिति इत्यनेन सूत्रेण जग्धादेशे जग्धत्त इति स्थिते झषस्तथोर्धोधः इत्यनेन तकारस्य धकारे जग्धः इति स्थिते पूर्वं पठितं सूत्रं स्मार्यमाणं वर्तते. सन्धिप्रकरणे सूत्रम् अस्माभिः पठितं झरोझरी इति. झरोझरी सवर्णे इति सूत्रं पठितं खलु. तत् कथयति मूले झरोझरी जग्धः इति कथयति. अनेन पाक्षिकः धकारलोप इत्यर्थः. जग्धः एतदनन्तरं मूले पूर्णविरामः स्थापनीयः. यतः अग्रे तत्र आदिकर्मणिक्तः इति विषयः उच्यमानः वर्तते. कथयति आदिकर्मणिक्त इति मूले अस्ति खलु. आदिकर्मणिक्तः कर्तरि च एवं खलु. व्याख्यातं प्राक्. ओह् अस्तु अस्तु, अयं भिन्नः विषयः. नाम झरोझरिसवर्ण इत्यनेन पूर्वधकारस्य लोपे सति जग्धः इति रूपं सिद्धं भवति. विकल्पेन भवति. यस्मिन् पक्षे अस्य धकारस्य लोपः न भवति तदा अस्य जष्टुं स्यात्. झलान् जश्चषि इत्यनेन जग्धः एवं किल. परन्तु मूले तु एकधकारयुक्तमेव रूपं प्रदर्शितं वर्तते. अस्तु. इदानीम् अग्रे आदिकर्मणिक्तः कर्तरि च कथयति. व्याख्यातं प्राक् नाम पूर्वमिदं सूत्रं व्याख्यातं वर्तते. आदिकर्मणि आदिकर्मणि यः विहितः क्तप्रत्ययः सः कर्तरि भावे कर्मणि चापि भवति इति सूत्रार्थः अस्माभिः पूर्वं पठितः.
व्याख्याता कथयति उदाहरणान्तरविवक्षया पुनरुपन्यासः इति। एवं खलु? नाम तत्सम्बद्धानि उदाहरणान्तराणि अत्र वक्तव्यानि सन्ति, अतः पुनः इदं सूत्रमत्र पठितं वर्तते। पूर्वं तु अस्माभिः आदिकरणयुक्तः कर्तरि च इत्यत्र उदाहरणद्वयं पठितं। प्रस्वेदितश्चैत्रः इति आदिकर्मार्थे पठितं। प्रस्वेदितन्तेन नाम प्रस्वेदितश्चैत्रः इत्यत्र आदिकर्मणि अपि कर्तरि पठितः क्तप्रत्ययः प्रस्वेदितन्तेन इति तु कर्मणि पठितः। सम्यक् अत्र कथयति क्षन्तव्यं प्रस्वेदितन्तेन इति भावे पठितः। इदानीम् अत्र कथयति उदाहरणान्तरविवक्षया पुनरुपन्यासः, नाम उदाहरणान्तरं वक्तव्यमस्ति इति कृत्वा अत्र पुनः अस्य सूत्रस्य उपन्यासः क्रियमाणः अस्ति इति भावः। तत्र व्याख्यायां भाष्यस्य उदाहरणं दत्तमासीत् खलु, प्रकृतः कटं देवदत्तः, तादृशमेव उदाहरणमत्रापि कथयन् अस्ति। किं कथयति पश्यन्तु, प्रकृतः कटं स इति। एवं खलु? तत्र कर्तुम् आरब्धवान् इत्यर्थः। आदिकर्म अस्माभिः पूर्वं पठितं खलु, अतः सः विषयः अत्र स्मर्तव्यः। कर्तुम् आरब्धवान्, प्रकृतः कटं सः, नाम सः कटं प्रकृतः, नाम कटं प्रकर्तुम् आरब्धवान् इति। कटस्य कर्मणः अनभिहितत्वात् द्वितीया, अतः कटम् इति भवति तत्र। सम्यक्। कर्तुः अभिहितत्वात् तच्छब्दात् प्रथमा सः इति। एवं खलु? अतः कर्तरि इदम् उदाहरणं वर्तते। कर्तरि नाम आदिकर्मार्थे सति कर्तरि इदं क्तप्रत्यय, कर्तरि अयं क्तप्रत्ययः भवति इति भावः। ततः चकारात् भावे कर्मणि चेत्युक्तं, नाम प्रकृतसूत्रे चकारग्रहणसामर्थ्यात् भावे कर्मणि अपि भवति। कति तत्र कर्मण्युदाहरति, प्रकृतः कटस्तेन, तेन कटः प्रकृतः इति कर्मणि अस्ति क्तप्रत्ययः प्रकृते। आदिकर्मार्थः तु सर्वत्रापि भवति। भावप्रयोगो वा कर्मप्रयोगो वा अथवा कर्तृप्रयोगो वा। प्रकृतः कटस्तेनेति। सम्यक्। एवं खलु? अग्रे तत्र पूर्वं पठितं सूत्रं प्रस्तौति मूले। निष्ठायामण्यदर्थे कः तस्य अर्थः पठितः भवन्तः स्मरेयुः। अण्यदर्थो भावकर्मणि ततः अन्यत्र निष्ठायां क्षियः दीर्घः स्यात्। तदनन्तरं क्षियो दीर्घः इत्यपि पठितं। दीर्घः क्षियः निष्ठा तस्य न स्यात्, क्षीणवान् इति उदाहरणं साधितं। सम्यक्। प्रकृते कथयति इति दीर्घः, निष्ठायामण्यदर्थे इति दीर्घः। परन्तु निष्ठायामण्यदर्थे सत्यं क्षियः दीर्घः स्यात्। सम्यक्। प्रक्षीणः इति प्रक्षीणः सः इति मूले यद् उदाहरणं दत्तमस्ति तत्र कथयति व्याख्याता आदिकर्मणि क्तः। मूले क्षियो दीर्घात् इति नत्वं प्रक्षीणः सः। आदिकर्मणि सति कर्तरि क्तप्रत्ययः प्रक्षीणः इत्यत्र इति भावः। आदिकर्मणि तु नाम आदिक्रियाविशेषः। सम्यक्। इति अत्रत्यः कश्चन विशेषः भवति। समीचीनम्। इदानीम् अग्रिमं सूत्रं वयं पठामः। षष्ठं सूत्रं भवति अग्रिमं। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते। वाक्रोशदैन्ययोः इति। एवं खलु? तत्र सूत्रे प्रथमं पदं भवति वा, द्वितीयं पदं भवति
आक्रोशदैन्ययोः आक्रोशश्च दैन्यञ्च आक्रोशदैन्ये तयोः आक्रोशदैन्ययोः एवं भवति। सम्यक्। अतः प्रकृते नाम विभक्तिः का चेत् सप्तमी विभक्ते द्विवचनान्तं भवति, इतरेतरयोगद्वन्द्वः भवति। अष्टाध्याय्याः क्रमे तत्र इतः पूर्वं क्षी धातोः प्रसङ्गः भवति। तत्र क्षियः निष्ठायामण्यदर्थे वा क्रोशदैन्ययोः एवं सूत्रक्रमः वर्तते खलु। अतः तद् अनुवर्तते, निष्ठायामण्यदर्थे इति च अनुवर्तते। व्याख्याता किं कथयति? अन्यदर्थे इत्यनुवर्तते, अन्यदर्थो भावकर्मणि इत्युक्तम् एवं खलु। तर्हि ततः भिन्नः अर्थः कः भवति? कर्तृर्थः। कथयति? आक्रोशे आदौ सूत्रार्थः द्रष्टव्यः। क्षियो निष्ठायां दीर्घो वा स्यात् आक्रोशे दैन्ये च एवं खलु। आक्रोशे उदाहरति क्षीणायुर्भवेति। कथयति? गत्यर्थः कर्मकश्लिष इति कर्तरिक्तः इदं पठिष्यते, अचिरेण पठिष्यते अग्रे। क्षीणायुर्भव इति उदाहृतं वर्तते। क्षितायुर्वा उदाहरणद्वयं, नाम विकल्पेन उक्तं खलु। नाम निष्ठाया क्षियः निष्ठायां दीर्घः वा स्यात्, नाम विकल्पेन भवति। दीर्घः यत्र तत्रैव निष्ठातकारस्य नकारः। वस्तुतः समस्तपदम् अत्र उदाहरणत्वेन प्रयुक्तं वर्तते। क्षीणम् आयुः यस्य सः क्षीणायुः इति। क्षितम् आयुः यस्य सः क्षितायुः। तर्हि समासे अत्र पूर्वपदे क्तान्तं पदं वर्तते। नाम सत्यं, समासे पूर्वपदं क्तान्तं वर्तते। सम्यक्। तत्र एतेन विकल्पेन दीर्घः क्रियते। दीर्घपक्षे एव क्षियो दीर्घात् इत्यनेन नत्वं, दीर्घः भावपक्षे तु नत्वं न। तत्र तु क्षित इति एवमेव तिष्ठति इति भावः। सम्यक्। अग्रे कथयति? दैन्ये उदाहरति क्षीणोऽयं तपस्वी। पूर्वं तु आक्रोशे उदाहर्तं क्षीणायुर्भव। आक्रोशः अस्ति कस्यचित्, अतः तादृशं वचनमुक्तं। क्षितायुर्भव एवं रीत्या आक्रोशः वर्तते। अग्रे क्षीणोऽयं तपस्वी क्षितो वा, अत्र दैन्ये अर्थे वर्तते। नाम तपस्वी क्षीणः वर्तते, दीनताभावापन्नः वर्तते इति भावः। नाम दैन्यं कीदृशं? नाम कृशः वर्तते इति भावः। तदेव अग्रे उच्यमानमस्ति खलु, कृश इत्यर्थः। एवं खलु। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता कथयति नीनदीभ्यां, मूले पश्यामश्चेत् नीनदीभ्यां स्नातेः कौशले इत्यस्ति। एवं खलु। तत्र नीनदीभ्याम् इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः द्विवचनान्तं भवति। निश्च नदी च निनद्यौ ताभ्यां निनदीभ्यां। सम्यक्। पञ्चमी विभक्तेः द्विवचनान्तं भवति। स्नातेः इत्यपि पञ्चम्यन्तं भवति। कौशले इति सप्तम्यन्तं भवति। षत्वसम्बद्धमिदं सूत्रं भवति आष्टमिकम्।
सहे साडस्सः इत्यतः सः इत्यनेन वर्तते। अपदान्तस्य मूर्धन्यः इति च अधिकारः अत्र वर्तते। व्याख्याता कथयति सस्य शः स्यादिति मूले आभ्यां स्नातेः सस्य शः स्यात् कौशले गम्ये इत्यस्ति। सम्यक्। सहे साडस्सः इत्यतः स इति षष्ठ्यन्तमनो वर्तते। अपदान्तस्य मूर्धन्यः इत्यपि अधिकृतमिति भावः। सूत्रार्थः उक्तः खलु। आभ्यां स्नातेः सस्य शः स्यात् कौशलविशेषः गम्यमानः स्यात्। तत्र उदाह्रियते निष्णातः शास्त्रेषु। कोऽर्थः निष्णात् इति? कुशल इत्यर्थः। तर्हि नि उपसर्गपूर्वकात् स्नाधातोः क्तप्रत्ययः। एवं खलु। ततः तत्र षत्वं प्रकृतसूत्रेण भवति। निनदीभ्यां स्नातेः कौशले। सम्यक्। निष्णात विभक्तिकार्यकृते निष्णातः इति रूपं सिद्धं भवति। आदिकर्मणिक्तः चेत् तर्हि कर्तरिक्तः अयं वक्तुं शक्यः। भूते चेत् तर्हि तु व्यवस्थान्तरं द्रष्टव्यम्। नदीष्ण इति नद्यां कुशलं स्नाति इति विग्रहः। मूले उक्तं खलु। नद्यां स्नाति इति नदीष्णः। सुपि इति कः? नाम नदी इति उपपदे सति स्नाधातोः सुपिस्थः। व्याख्याता कथयति सुपिस्थः इत्यत्र सुपि इति योगविभागात् क इत्यर्थः। सुपिस्थः इति योगविभागात् अत्र कप्रत्ययः भवति इति। सम्यक्। अतः नदी स्ना का आतोलोपीटि च नदी स्न अ प्रकृतसूत्रेण निनदीभ्यां स्नातेः कौशले एतेन षत्वं भवति। नदीष्ण विभक्तिकार्यकृते नदीष्णः इति प्रयोगः सिद्धः भवति। सम्यक्। मध्ये षत्वविधायकं सूत्रद्वयम् इतोपि वर्तते, सूत्रत्रयं वर्तते। तत्र विशेषम् अदृष्ट्वा व्याख्याता तु साक्षात् क्तप्रत्ययविधायकं सूत्रं प्रति अग्रे गच्छन्नस्ति, गत्यर्थः इत्यादि। परन्तु अस्माभिः तु मध्ये षत्वसम्बद्धं सूत्रत्रयं पठनीयं वर्तते। तत्प्रकरणस्थमेव साक्षात् अग्रिमम् अव्यवहितं सूत्रं पठ्यमानं वर्तते। मूले पश्यामः। सूत्रं प्रतिष्णातम् इत्यस्ति। तत्र सूत्रमिति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। ततः प्रतिष्णातम् इत्यपि प्रथमान्तमेव भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र मूले उच्यते प्रतेः स्नातेः षत्वं। प्रति उपसर्गपूर्वात् स्नाधातोः षत्वं भवति। सम्यक्। प्रतिष्णातं सूत्रं। परन्तु सूत्रार्थः एतावानेव न पर्याप्तः। नाम प्रति उपसर्गपूर्वकात् स्नाधातोः क्तप्रत्ययः परतः धातोः सकारस्य षकारस्य निपातनम् अत्र क्रियते। एवं खलु। सूत्रार्थे गम्यमाने नाम प्रतिष्णातं सूत्रं भवति इति भावः। तर्हि अर्थः कः तस्य? शुद्धम् इत्यर्थः। मूले उक्तं खलु प्रतिष्णातं सूत्रं शुद्धम् इत्यर्थः। इदं सूत्रं प्रतिष्णातं वर्तते इति भावः। नाम शुद्धं वर्तते इति भावः। निपातनमत्र षत्वस्य क्रियते। कथयति अन्यत्र प्रतिस्नातं। सूत्रार्थात् भिन्नः अर्थः यदि स्यात् तदा तु प्रतिस्नातम् इत्येव तत्र षत्वं न भवति इति भावः। इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं मूले अस्ति कपिष्ठलो गोत्रे इत्यस्ति।
कपिष्ठलः इति प्रथमान्तं भवति, गोत्रे इति सप्तम्यन्तं भवति। समीचीनं। तत्र अर्थः कः इति चेत् गोत्रार्थे गम्यमाने कपि पूर्वकात् स्थल शब्दः यः अस्ति, कपि इति पूर्वपदं भवेत्, ततः परतः स्थल इति शब्दः भवेत्, तस्य स्थलशब्दस्य सकारस्य स्थाने षत्वं भवति। कपि स्थल, कपि ष्ठल, ष्टुत्वेन थकारस्य ठकारः भवति कपिष्ठलः, गोत्रत्वं गम्यमानं स्यात्। कपिष्ठलो नाम यस्य कापिष्ठलिः पुत्रः। कपिष्ठल इति गोत्रविशेषवाचकशब्दः वर्तते, तस्य पुत्रः कापिष्ठलिः इति भवति, अत इञ इति इञप्रत्ययः भवति। कपिष्ठलो नाम यस्य कापिष्ठलिः पुत्रः, गोत्रे किं प्रत्युदाहरणं, कपीनां स्थलं कपिस्थलम् एवं खलु। तर्हि यदि गोत्रार्थः नास्ति तदा षत्वमपि न भवति, अतः कपिस्थलम् इति तत्र उदाहरणं भवति इति भावः। समीचीनम्। अग्रे अग्रिमं सूत्रं पश्यामः। विकुशमिपरिभ्यस्थलम्, विकुशमिपरिभ्यः इति पञ्चम्यन्तं भवति, स्थलम् इति प्रथमान्तं भवति। विश्च कुश्च शमिश्च परिश्च, विकुशमिपरयः तेभ्यः विकुशमिपरिभ्यः, इतरेतरयोगद्वन्द्वः। तदेव सहे साडसः पदान्तस्य मूर्धन्येति अधिकारः सर्वत्र अस्ति येषु सूत्रेषु। व्याख्याता कथयति क्षन्तव्यः, मूले सूत्रार्थः उच्यते एभ्यः, एभ्यः नाम केभ्यः, विकुशमिपरिभ्यः। विकुशमिपरिभ्यः स्थलस्य सस्य शः स्यात्, नाम स्थलशब्दस्य यः सकारः वर्तते तस्य षत्वं भवति इति भावः। विष्ठलं, कुष्ठलं, शमिष्ठलं, परिष्ठलम् इत्यादीनि उदाहरणानि भवन्ति। विशिष्टं चेतस्थलं च विष्ठलं, कुष्ठलं, कुत्सितम् एतत्स्थलं च कुष्ठलं, शमिनां स्थलं शमिष्ठलम् एवं खलु। परिष्ठलं, परितः स्थलं परिष्ठलम् इति अत्र षत्वं भवति सकारस्य, सर्वत्रापि षत्वानन्तरं ष्टुनाष्टुः इत्यनेन ष्टुत्वमपि भवति। इमानि रूपाणि सिद्धानि भवन्ति। समीचीनम्। इदानीं तत्र क्तप्रत्ययविधानम् उच्यमानं वर्तते अग्रे। एतावता अस्माभिः क्तप्रत्ययः भूते पठितः, केन, निष्ठा इत्यनेन, एवं खलु। तदनन्तरम् आदिकर्मणि निष्ठा वाच्या इति आदिकर्मणि सति कर्तरि भावकर्मणोः च क्तप्रत्ययः पठितः। अधुना कर्तरिक्तप्रत्ययः विशेषेण अग्रे पठ्यमानः अस्ति अस्माभिः। नाम तृतीयं सूत्रम् इदानीं वयं क्तप्रत्ययविधायकं पठन्तः स्मः। वस्तुतः तृतीयं वचनम् एकं तु तत्र वार्तिकम् अस्ति मध्ये। आदिकर्मणि क्तः कर्तरि च इत्यनेन तु अर्थनिर्देशः कृतः, तावदेव। विधायकं तु वार्तिकम् अस्ति, एवं खलु। अस्तु, व्याख्याता इङ्गितं करोति गत्यर्थ इति उक्त्वा। मूले पश्यामश्चेत् अस्मत् पुरतः सूत्रं भवति गत्यर्था कर्मकश्लिषशींस्था सवसजनरुहजीर्यतिभ्यश्च इति अस्ति। समीचीनम्। अत्र सूत्रस्य
पदच्छेदः कर्तव्यः, पदपरिचयः अस्माभिः प्राप्तव्यः वर्तते। तत्र अस्मिन् सूत्रे प्रथमं पदं भवति गत्यर्थः कर्मकश्लेषशीङ्स्थासवसजनरुहजीर्यतिभ्यः, पञ्चमी विभक्तेः बहुवचनान्तं भवति। द्वितीयं पदं भवति च, तदिदम् अव्ययं भवति। तत्र विग्रहः द्रष्टव्यः। गतिः अर्थः येषान्ते गत्यर्थाः। व्याख्याता कथयन् विग्रहविषये पश्यन्तु। गत्यर्था, अकर्मका, श्लिषा, शीं, स्था, आस, वन, जान, रोह, जीर्यति, येषां दशानां द्वन्द्वः, इतरेतरयोगद्वन्द्वः भवति। गत्यर्थाकर्मकश्लिषशींस्थासवसजनरुहजीर्यतयः तेभ्यः, गत्यर्थाकर्मकश्लिषशींस्थासवसजनरुहजीर्यतिभ्यः। समीचीनम्। अग्रे कथयति लः कर्मणि च भावे च कर्मकेभ्यः इत्यतः भावे कर्मणीति। आदिकर्मणि क्तः कर्तरि च इत्यतः कर्तरि इति चानुवर्तते। तृतीयाध्यायस्य चतुर्थपादस्य अयं सन्दर्भः अस्ति खलु, अतः तत्र अनुवृत्तिक्रमः बुद्धौ संस्थाप्य अत्र सूत्रार्थाय यत्नः कर्तव्यः। समीचीनम्। इदानीं सूत्रार्थः कः कृतः वर्तते इति द्रष्टव्यं। तदाह एभ्यः इत्यादि, एभ्यः नाम गत्यर्थादिभ्यः, एभ्यः ये सूत्रे पठिताः वर्तन्ते। कर्तरिक्तः स्यात् भावकर्मणोश्च, एभ्यः धातुभ्यः कर्तरिक्तप्रत्ययः नाम गत्यर्थकाः ये भवन्ति तेभ्यः तु नाम तेषां सकर्मकत्वात् कर्मणि कर्तरि च प्रत्ययाः भवितुमर्हन्ति। अकर्मकाः ये सन्ति तेभ्यः तु भावे कर्तरि च क्तप्रत्ययः भवेत्। प्रत्ययः नाम प्रत्ययः एकः एव प्रत्ययः, क्तप्रत्ययः एव अत्र चर्च्यमानः अस्ति। व्याख्याता कथयति कर्तरि इत्येव अनुवृत्तौ भावकर्मणोर्न स्यादिति तयोरप्यनुवृत्तिः। एवं खलु। आदिकर्मणि क्तः कर्तरि इत्यतः कर्तरि इति अनुवर्तते। अस्तु लः कर्मणि इत्यतः भावे कर्मणि इति अपि अनुवर्तते। सम्यक्। नाम व्याख्यातुः अत्र अभिप्रायः अस्ति कर्तरि इत्यस्यैव अनुवृत्तिः यदि स्यात्, कुतः आदिकर्मणि क्तः कर्तरि च इति, तथा चेत् भावकर्मणोः अर्थयोः क्तप्रत्ययस्य विधानं न स्यात्। तथा चेत् अत एव अत्र लः कर्मणि च भावे च कर्मकेभ्यः इत्यतः भावे कर्मणि इत्यनयोः अनुवर्तनं गृह्यते अथवा स्वीक्रियते इति उच्यते। समीचीनम्। उदाह्रियते। गङ्गां गतः गत्यर्थकात् उदाह्रियते। कर्तरिक्तः व्याख्यातः कथयति नाम कर्तरिक्तः नाम अयं क्तप्रत्ययः कर्तरि वर्तते। वानवः। गङ्गां प्राप्त इति कथयति आप्लव्याप्तौ उपसर्गवशाद् गतौ वर्तते, नाम प्राप्तः इत्यत्र। गङ्गां गतः इति एकमुदाहरणं गत्यर्थकस्य परमुदाहरणं प्राप्तः, उपसर्गपूर्वकात् गत्यर्थकमेव तस्यापि भवति इति। अतः कर्तरिक्तप्रत्ययः प्रकृते वर्तते। द्वितीयः विषयः कः उक्तः? अकर्मकात्। म्लानः सः, म्लानः स इति कथयति क्षीण इत्यर्थः। तर्हि म्लानः इत्यत्र म्लयि हर्षक्षये इति धातुः भवति, तस्य आत्वं भवति, क्तप्रत्ययः म्लात कथयति संयोगादेः इति निष्ठानत्वं, संयोगादेरातो धातोर्ण्वतः इति सूत्रं खलु पठितम्। अतः एतेन सूत्रेण निष्ठानत्वम् अत्र भवति इति भावः। समीचीनम्। म्लानः सः इति सिद्ध्यति। ततः तर्हि प्रकृते कर्मकः धातुः चेत् प्रत्ययः कस्मिन् अर्थे?
इति चेत् अयं कर्तृर्थे प्रत्ययः अवगन्तव्यः। आलिङ्गितवान् इत्यर्थः कथयति। ननु अस्तु, तद् ननु इत्यतः अग्रिमः विचारः अस्ति। ततः पूर्वम् उदाहरणं पश्यामः। लक्ष्मीम् आश्लिष्टः हरिः, श्लिषधातोः उदाहरणमुच्यते। तत्र आङ्गोपसर्गपूर्वकात् श्लिषधातोः क्तप्रत्यये सति आश्लिष्टः, श्लिषधातुः सेट् अतः इडागमः भवति। श्लिष्टः, श्लिष् नैव अनिडेव श्लिष्टः इति भवति। इति श्लिषधातुसम्बद्धम् इदं रूपमत्र दत्तम्। श्लिषधातुः यदि अकर्मकः वर्तते तर्हि तु नैव। श्लिषु दाहे इति एकं वर्तते, सकर्मकः वर्तते। श्लिष आलिङ्गने इति यदि अस्ति सः तु सकर्मकः अस्ति। सकर्मकः यदि अस्ति तर्हि तु कर्मणि लक्ष्मीम् आश्लिष्टः हरिः इति खलु उच्यमानमस्ति। हरिः लक्ष्मीम् आश्लिष्टः, तथा चेत् कर्तरि अत्र क्तप्रत्ययः इति वक्तव्यम्। सकर्मकात् कर्मणि कर्तरि अपि भवितुमर्हति खलु। लक्ष्मीम् आलिङ्गितवान् अस्ति इति भावः। सम्यक्। तेषु तेषु अर्थविशेषु सत्सु भूतार्थोऽपि अत्र वर्तते। अग्रे ननु अकर्मकत्वादेव सिद्धे शीङादीनां पुनर्ग्रहणं व्यर्थमित्यत आह। श्लिष एतदनन्तरं शीङ, स्था, आस, वस, जन, रुह, जीर्यति एवं खलु। एतेषां ग्रहणं किमर्थमुच्यते? गत्यर्थाकर्मक, अकर्मक इत्युक्तं खलु। म्लान् इत्यादीनि रूपाणि साधितानि एव खलु। तर्हि शीङादीनां ग्रहणं न कर्तव्यम् इत्यतः किमाह शेषम् अधिशयित इति मूले पश्यन्तु। शेषे शयितवान् इत्यर्थः। कथयति च अग्रे अधिशींस्थासां कर्म इति शेषः कर्म अतः न अकर्मकत्वात् इह प्राप्तिरिति भावः। एवं खलु वा न वा? तत्र उपसर्गभेदकारणात्, उपसर्गप्रयोगकारणात् सकर्मकत्वम् अधि उपसर्गपूर्वकस्य शीङ् धातोः जायते। श्लिषः अनन्तरं शीङ् इति अकर्मकः धातुः अस्ति खलु। परन्तु अधिशींस्थासां कर्म इत्यनेन शेषः कर्म भवति तत्र। अतः शेषम् अधिशयितः, यथा वैकुण्ठम् अधितिष्ठति अथवा अधिशेते इति पूर्वं पठितानि खलु कारकेषु उदाहरणानि। इदं सूत्रमपि तत्रैव पठितमस्ति अस्माभिः। किम्? अधिशींस्थासां कर्म इति। किमुक्तम्? अतः न अकर्मकत्वात्, अतः न अकर्मकत्वादिह प्राप्तिरिति भावः। नाम अकर्मकत्वात् प्रकृतप्रत्ययस्य प्राप्तिर्नास्ति इति कृत्वा पृथग्ग्रहणं कृतं वर्तते। नाम अधिशयित इत्यादि प्रयोगाणां सिद्ध्यर्थम् अत्र पृथग्ग्रहणं कृतं वर्तते इति भावः। अधिशीत इडागमः धातोः गुणः आयादेशः अधिशयित इति भवति। शेषम् अधिशयितः। अग्रे च उदाहृतं वैकुण्ठम् अधिष्ठितः। शेषम् अधिशयितः एतदनन्तरं पूर्णविरामः लुप्तः अस्ति, सः योजनीयः। तदनन्तरम् अग्रिमम् उदाहरणमत्र द्रष्टव्यं। किं? वैकुण्ठम् अधिष्ठितः इति। तत्र अत्रापि स एव विचारः समानः। स्थाधातु अकर्मकः, तथापि अकर्मकत्वात् प्रकृतप्रत्ययः सिद्धो न भवति। यतः अधि उपसर्गपूर्वकात् स्थाधातोः
वैकुण्ठः कर्म भवति, अतः सकर्मकत्वम् अधि उपसर्गपूर्वकस्य स्थाधातोः सम्पद्यते इति कृत्वा अकर्मकात् इत्यनेन तु अत्र क्तप्रत्ययः न सम्भवति इति कृत्वा पृथक्तया अत्र ग्रहणं कृतमस्ति। एवं खलु व्याख्याता कथयति वैकुण्ठे स्थितवान् इत्यर्थः। अधिशींस्थासाङ् इति वैकुण्ठः कर्म अतो नाकर्मकत्वाद् इह प्राप्तिः इत्युच्यते। श्लीषशींस्थास आस इति धातुः अस्ति अग्रे वनवः, तत्र उदाह्रियते शिवमुपासित इति मूले अस्ति खलु। शिवम् उपासितः, तर्हि प्रकृते आसधातुः अकर्मकः, तथापि प्रकृते उपसर्गपूर्वकात् सकर्मकत्वं जायते, अतः अकर्मकात् इति वचनेन न प्राप्तम् इति आसधातोः पृथक् ग्रहणं सूत्रे कृतं वर्तते इति भावः। व्याख्याता कथयति शिवं परिचरितवान् इत्यर्थः। उपवेशनार्थकत्वे अकर्मकत्वे अपि इह उपसर्गवशेन अर्थान्तरे सकर्मकत्वात् अकर्मकेत्यनेन न प्राप्तिरिति भावः। कस्य न प्राप्तिः? क्तप्रत्ययस्य न प्राप्तिरिति भावः। अतः आसधातोः ग्रहणं कृतं वर्तते। अतः शिवम् उपासितः इति प्रयोगः चापि अत्र सिद्धो भवति इति भावः। सम्यक्। ततः अग्रे वसधातुः अस्ति खलु अग्रे, तत्र गत्यर्थाकर्मकश्लीषशींस्थासवस एवं तत्सम्बद्धम् उदाहरणं प्रदीयमानं वर्तते। हरिदिनम् उपोषित इति मूले पश्यन्तु। हरिदिनम् उपोषितः मानवः, कः अर्थः हरिदिनम् उपोषितः? हरिदिनविशेषः यः वर्तते तस्य उपवासं कृतवान् इति भावः। कथयति वसति क्षुधो रिट् इति वस् नाम उपसर्गपूर्वकात् वसधातोः क्तप्रत्ययः गत्यर्थाकर्मके इत्यादि सूत्रद्वारा वसति क्षुधो रिट् इत्यनेन इडागमः उपवस ईत यजादित्वात् सम्प्रसारणं वचिस्वपि यजादिनाङ्गिति उप उस तद् पूर्वरूपादिकं भवति। शासि वसि गसीनाञ्च इति षत्वं वप क्षन्तव्य उप उष इत उप उषित गुणः उपोषित एवं खलु। हरिदिनम् उपोषितः कथ्यते हरिदिनेन भुक्तवान् इत्यर्थः। नाम एकादश्यादिदिनं भवति यदा तद् हरिदिनम् इत्युच्यते पुराणादिषु। सम्यक्। कथ्यते उपान्वध्यां वसः इति हरिदिनं कर्म कारकेषु पठितं खलु। अतः उपसर्गपूर्वकः वसधातुः अत्र सकर्मकः सम्पद्यते। अतः प्रकृते अकर्मकात् अकर्मकवचनेन क्तप्रत्ययः न प्राप्तः इति कृत्वा सूत्रे वसधातोः ग्रहणं कृतमिति भावः। सम्यक्। कथयति ततश्चाकर्मकत्वाभावादप्राप्तिः अस्तु। जनधातुः अग्रे अस्ति खलु, तत्र उदाह्रियते रामम् अनुजात इति मूले अस्ति खलु। रामम् अनुजातः तत्र कथयति अनुकृतवान् इत्यर्थः। अनुसृत्य जातवान् इति वा। कथयति ततश्च अकर्मकत्वाभावादप्राप्तिः। अनु उपसर्गपूर्वकस्य जनधातोः प्रकृते तत्र सकर्मकत्वं भवति। केवलस्य जनधातोः तु अकर्मकत्वम् अस्ति एव खलु। तर्हि रामानन्तरं यः जातः वर्तते
एतस्मिन् अर्थे पूर्वकात् जनधातोः क्तप्रत्ययः भवतु तदर्थं सूत्रे जनधातोः ग्रहणं कृतं वर्तते। जनसनघनान् सञ्जरोः इत्यनेन अत्र आत्वमपि समर्थव्यं। जनधातोः आ इति भवति नकारस्य स्थाने, अतः जाता अनुजाता इति भवति। अत्रापि तदेव उपसर्गबलात् जनधातोः सकर्मकत्वं भवति। अतः रामम् इति कर्मणि द्वितीया श्रूयते। सम्यक्। ततश्च अकर्मकत्वाभावाद् अप्राप्ति इति उक्तमेव। एवं खलु। गत्यर्था कर्मकश्लेष शींस्थासवदन रूह रूह इति धातुः अस्ति खलु अग्रे, तत्र कथयति गरुडमारूढ इति मूले उक्तं खलु। गरुडमारूढः कथयति उपक्रान्तवान् इत्यर्थः। अत्रापि तद्वदेव, नाम रुहधातुः स्वतन्त्रः तु अकर्मकः, आम् उपसर्गपूर्वकतया तस्य सकर्मकत्वं जायते। सकर्मकत्वकारणात् प्रकृते तत्र अकर्मक इति वचनेन न प्राप्तं, नाम सूत्रे एव अकर्मक इति वचनेन कृतप्रत्ययः न प्राप्तः, अतः रुहधातोः ग्रहणमत्र कृतम् इति भावः। ततः तदेव उपक्रान्तवान् इत्यर्थः इति तु उक्तमेव, नाम गरुडस्य उपरि उपविष्टवान् इति भावः। गरुडमारूढः इत्येतस्य अन्तिमः धातुः यथार्थाकर्मश्लेषसिंस्थासवसजनरूह जीर्यति इति अस्ति खलु, नाम जृ वयोहानो इति धातुः गृहीतः इति चिन्तयामि। स एव व्याख्याता कथयति विश्वम् अनुजीर्ण इति, मूले अस्ति खलु विश्वम् अनुजीर्णः। एवं खलु कथयति हतवान् इत्यर्थः व्याप्तवान् इति वा अकर्मकत्वाभावाद् अप्राप्तिः, नाम अनुपसर्गपूर्वकात् प्रकृते जृधातोः सकर्मकत्वं जायते इति भावः। कथयति जृधातोः कर्तृक्तः ऋत इद्धातोः इति इत्थं रपरत्वं हरिचति दीर्घः रताभ्याम् इति नत्वं णत्वं नाम अनुजीर्ण इत्यत्र इति भावः, प्रक्रियादर्शिता इति भावः। सम्यक्। कथयति पक्षे प्राप्ता गङ्गा तेन, कथयति कर्तरिप्रत्ययाभावपक्षे इत्यर्थः। एवं खलु। इदानीं गङ्गां प्राप्तः, गङ्गां गतः अथवा गङ्गां प्राप्तः इत्यत्र तु क्तप्रत्ययः कर्तरि वर्तते, परन्तु प्राप्ता गङ्गा तेन इत्यत्र तु क्तप्रत्ययः कर्मार्थे वर्तते, अतः गङ्गा तत्र कर्मत्वेन विवक्षिता वर्तते। समीचीनम्। अतः एवं रीत्या अत्र उदाहरणानि अवगन्तव्यानि, एवमेव भावे अपि स्युः, तत्र उदाहरणानि द्रष्टव्यानि। प्राप्तन्तेन, आसितन्तेन इत्यादिषु भावे क्तप्रत्ययः अवगन्तव्यः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं क्तप्रत्ययविधायकम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। व्याख्याता इङ्गितं करोति तोधिकरणे च, मूले सूत्रं पश्यामश्चेत् तोधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः इति अस्ति सूत्रम्। सूत्रस्य पदपरिचयम् आदौ प्राप्नुमः। तत्र क्तः इति प्रथमान्तं भवति, अधिकरणे इति सप्तम्यन्तं भवति,
तदनन्तरं च इति अव्ययं भवति। ततः द्रव्यगतिप्रत्यवसानार्थेभ्यः इति पञ्चम्यन्तं पदं भवति। व्याख्याता कथयति द्रव्यं गतिः प्रत्यवसानञ्च अर्थः येषाम् इति विग्रहः। नाम द्रव्यं च गतिश्च प्रत्यवसानञ्च द्रव्यगतिप्रत्यवसानानि तानि अर्थः येषाम् एवं खलु। ते द्रव्यगतिप्रत्यवसानार्थाः तेभ्यः द्रव्यगतिप्रत्यवसानार्थेभ्यः इति अत्र विग्रहः कर्तव्यः। अग्रे कथयति व्याख्याता द्रव्यार्थेभ्यः गत्यर्थेभ्यः प्रत्यवसानार्थेभ्यश्च इति यावत् नाम धातुभ्यः इति भावः। तत्र मूले उक्तं खलु एभ्यः अधिकरणे क्तः स्यात् एवं खलु। चतुर्थमिदं विधानं क्तप्रत्ययस्य अस्माभिः पठ्यमानम् अस्ति। निष्ठा, ततः आदिकर्मणि निष्ठावाच्या, ततः गत्यर्थाकर्मकश्लिषशींसासवसजनरुहजीर्येभ्यश्च अधुना क्तोऽधिकरणे इत्यादि सूत्रम्। इदञ्च अत्र च क्तप्रत्ययः अधिकरणार्थे अस्माभिः पठ्यमानः वर्तते। अपि च चाद्यथा प्राप्तमिति नाम कर्मकर्तृभावेष्वपि यथा सम्भवम् इत्यर्थः। नाम तत्र धातूनां योग्यतानुसारं कर्मकर्तृभावेष्वपि यथा सम्भवम् अयं क्तप्रत्ययः अधिकरणार्थे भवति इति भावः। कथयति अग्रे द्रव्यम् इत्यस्य विवरणं। नाम द्रव्यम् इत्यस्य किं विवरणम् अथवा कः अर्थः इति चेत् कथयति स्थैर्यम् इति। द्रव्यं स्थैर्यं कथयति स्थिरीभवनम् उपवेशनशयनादिक्रियेति यावत् उपवेशनं शयनं शयनादिक्रिया नाम यत्र स्थिरता भवति तादृशं। तत्र कथयति मुकुन्दस्यासितमिदमिति मूले व्याख्याता कथयति श्लोकोऽयं मुकुन्दस्य आसितम् इदं कथयति आस्यते अस्मिन् इति आसितम्। नाम आसधातोः क्तप्रत्ययः अत्र अधिकरणार्थे वर्तते इति भावः। मुकुन्दस्य आसितमिदं कथयति आसनमित्यर्थः द्रव्यार्थस्य उदाहरणमिदं। श्लोकस्य अस्मिन् पादे द्रव्यार्थस्य इदम् उदाहरणं वर्तते एवं खलु। अतः मुकुन्दः नाम कृष्णस्य नामान्तरम्। ततः इदं यातं रमापतेरिति गत्यर्थस्य उदाहरणमिदं। कथयति यायते गम्यते अस्मिन्निति यातं मार्गः इत्यर्थः। इदं रमापतेः यातं वर्तते नाम रमापतेः इदम् अयं मार्गः वर्तते इति भावः। प्रत्यवसानार्थकस्य उदाहरणं दीयते। भुक्तमेतद् अनन्तस्येति मूले पश्यन्तु। भुक्तमेतद् अनन्तस्य भुज्यते अस्मिन् इति भुक्तं भोजनस्थानम् इत्यर्थः। नाम इदं भुज्यते अस्मिन् इति भुक्तं कथेनास्ति खलु। भुज्यते अस्मिन् इति भुक्तं भोजनस्थानं नाम एतद् अनन्तस्य भुक्तं वर्तते। यस्मिन् स्थाने भोजनं कृतवान् तदिदं भुक्तं वर्तते। समीचीनम्। अथवा यस्मिन् भोजनं कृतवान् तदिदं पात्रादिकमपि भवितुमर्हति। सम्यक्। अग्रे किमुक्तं तत्र श्लोके ऊचुर्गोप्यो दिदृक्षवः नाम एवं दिदृक्षवः गोप्यः एवं ऊचुः एवम् उक्तवत्यः इति भावः। नाम इदं
मुकुन्दस्य आसितं वर्तते, इदं रमापतेः यातं वर्तते, इदं च भुक्तं वर्तते, नाम अयम् इदं मुकुन्दस्य आसनं वर्तते, अयं मुकुन्दस्य मार्गः वर्तते, इदं च तत्पात्रं वर्तते यत्र मुकुन्देन खादितं वर्तते इति भावः। सम्यक्। कथयति अधिकरणवाचिनश्च इति त्रिष्वपि कर्तरि षष्ठी तत्कारकप्रकरणे अस्माभिः पठितमासीत्, भवन्तः स्मरेयुः। विभक्त्यर्थप्रकरणे कर्तरि षष्ठी वर्तते सर्वत्रापि। मुकुन्दस्य, मुकुन्दः तत्र कर्ता सर्वत्रापि। रमापतेः, रमापतिः कर्ता, अनन्तः कर्ता, अतः तत्र कर्तरि षष्ठी भवति। अधिकरणवाचिनश्च एवं खलु। पक्षे इति मूले उक्तवान् खलु, किं पक्षे आसेः अकर्मकत्वात् कर्तरि भावे च, एवं खलु। अधिकरणे प्रत्ययाभावपक्षे तद् विवक्षाधीनं भवति खलु। आसेः अकर्मकत्वादिति, ततश्च न कर्मणि क्त इत्यर्थः। तर्हि पश्यन्तु, पक्षे आसेः अकर्मकत्वात् कर्तरिभावे च। पश्यन्तु, आसितो मुकुन्दः, अत्र कर्तरि क्तप्रत्ययः, नाम मुकुन्दः उपविष्टवान् इति भावः, अथवा उपविष्टः अस्ति इति भावः। आसितं तेन इति भावे प्रयोगः। सम्यक्। तदेव आसितो मुकुन्द इति आसितवान् इत्यर्थः इति कथयति व्याख्याता। आसितं तेन इति भावे उदाहरणमिदम्। अग्रे च कथयति, गत्यर्थेभ्यः कर्मणि कर्तरि च। गत्यर्थकाः यदि धातवः तेभ्यः तु कर्मणि कर्तरि भविष्यन्त्येव, भवत्येव। कथयति, तेषां सकर्मकतया कर्तरि कर्मणि च क्तः न तु भावे इत्यर्थः। लः कर्मणि च इत्यत्र अदर्शनात् इति भावः। सम्यक्। तर्हि कर्तरि कर्मणि च इत्युक्तं खलु। रमापतिरिदुन्यातः, अयं क्तप्रत्ययः अत्र कर्तृर्थे, नाम रमापत्यर्थे विहितः वर्तते। कर्मणि तेन इदं यातम्, एवं खलु। यथा गत्यर्थकः धातुः या धातुः, अतः तेन इदं यातम् इति कर्तरि क्तप्रत्ययः वर्तते। तदा भुजेः कर्मणि व्याख्यातः, भुजेः कर्मणि इति कथयति, भक्षणार्थकात् कर्मणि क्तः न तु भावे सकर्मकेभ्यः भावे प्रत्ययस्य लः कर्मणि इत्यत्र अदर्शनात् नापि प्रत्यवधानार्थकेभ्यः कर्तरि अनभिधानात् इति भावः। भुजेः कर्मणि अनन्तेन इदं भुक्तं। सम्यक्। अग्रे कथयति, कथं भुक्ताः ब्राह्मणाः इति प्रयोगः कथं। कथयति, भुजेः कर्तरि क्ताभावस्य क्तस्य अभावस्य उक्तत्वात्, क्ताभावस्य अर्थात् क्तस्य अभावस्य उक्तत्वात् इति भावः समाधत्ते। भुक्तम् अस्त्येते, भुक्तम् अस्त्येषामिति मूले पश्यन्तु। कथं भुक्ताः ब्राह्मणाः इति कथयति, भुक्तम् अस्ति येषाम् इति मत्वर्थीयोच्। कथयति, नाम मत्वर्थीय नाम अर्ष आदिभ्योच् इति भुक्तशब्दस्य तत्र अर्ष आदिगणे अन्तर्भावं कृत्वा एवं रीत्या अत्र उदाहरणं भवति इति भावः। सम्यक्। कथयति, अत्र गत्यर्थेभ्यः भावेऽपि क्तप्रत्ययः अस्ति एव अविशेषात्। अजर्यन् सङ्गतम् इति सूत्रे, अनेकमन्यपदार्थे इति सूत्रे च भाष्ये गत्यर्थेभ्यः भावे क्तप्रत्ययस्य अभ्युपगमात् चेति शब्देन्दुशेखरे विस्तरः, नाम तेन गतं भावप्रयोगः अयं, तेन पठितं भावप्रयोगः अयं, तेन लिखितं भावप्रयोगः अयं। नाम सकर्मकेभ्यः अपि, वस्तुतः गत्यर्थकेभ्यः अपि भवति, सकर्मकेभ्यः अपि भावे प्रयोगः सम्भवति। नाम कर्मणः अविवक्षातः तत्र सकर्मकेभ्यः कर्मणः अविवक्षायां भावप्रयोगः, गत्यर्थकेभ्यो भावे प्रयोगः भवति इति भाष्ये उक्तं वर्तते इति शब्देन्दुशेखरे उक्तं वर्तते। नाम तेन गतम् अथवा तेषां गतं, सतां गतं, सद्भिः गतम्, एवं रीत्या भावप्रयोगाः गत्यर्थकेभ्यः अपि भवन्ति इति
अत्र प्रतिपादितं। सम्यक्। इतः अग्रे वर्तमाने केचन प्रत्ययाः वक्ष्यन्ते। क्तप्रत्ययः वक्ष्यते वर्तमाने, तद् वयम् अग्रे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अयम् 28 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।